तिष्ठ मे धीतिष्ठ मे त्रातश्च मे स्वरश्च मे लोकश्च मे श्रावश्च मे स्वतिश्च मे ज्योतिश्च मे स्वच्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चेतञ्च मे चेतञ्च म आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोतञ्च मे दक्षश्च मे बालञ्च मे जन्नेन कल्पन्ताम् ओजश्च मे साहश्च म आत्मा च मे तनु च मे शर्म च मे वर्म च मे अंगानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च म आयुश्च मे जरा च मे जनेन कल्पन्ताम् ज्येष्ठं च म आधिपत्यं च मे मनुष्य मे भाम च मे मच मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षिमा च मे द्राघिमा च मे विधं च मे विधे च मे जनेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगत् च मे धनं च मे विश्वश्च मे मह च मे पीडा च मे मोहश्च मे जातं च मे जनिष्यमाणं च मे सुखं च मे सुखितं च मे जनेन कल्पन्ताम् ऋतं च मे मितं च मे यत्नं च मे नाम्यं च मे जीवात् मे दीर्घात्मं च मे नमितं च मे भयं च मे सुखं च मे शयनं च मे सुखात् मे सुखं च मे जनेन कल्पन्ताम् यन्ता च मे धर्ता च मे क्षेमं च मे ऋतिश्च मे विश्वाश्च मे महश्च मे